नक्षत्राणि रूपम् अश्विनो व्याप्तम् इष्टं मनिषाण अमन्मनिषाण सर्वं मनिषाण ॐ हिरण्यवर्णां हरिणीं सुवर्णरथसस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः तां महावः जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गावश्वन् पुरुषानहम् अश्वपूर्वां रथमद्यां हस्तिनाथप्रमोदिनीं श्रियं देवीमुपज्ञते श्रीर्मा देवी रुषदां कान्सोऽस्मितां हिरण्यप्राकारां मात्वां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिमोपक्वये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवदुष्टामुदारां